ओम मुनित्रयं नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र शैशिकप्रकरणे स्मः। तद्धितेषु शैशिकप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे 12 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं तत्र सर्वादौ सूत्रं पठितवन्तः। युष्मदस्मदोरन्यतरस्यां खञ्च इदञ्च सूत्रं चतुर्थाध्यायस्य तृतीयपादस्य प्रथमं सूत्रं भवति। तेन सूत्रेण युष्मद् अपि च अस्मद् इत्यस्मात् शब्दात् विकल्पेन खञ् प्रत्ययः अपि च छ प्रत्ययः भवति। शैशिके अर्थे पक्षे तावत् अण प्रत्ययः भवति इति उच्यते। ततः तत्र युवयोः युष्माकं वा अयम् इत्यस्मिन् विग्रहे तत्र छ प्रत्यये सति युष्मदीयः अस्मदीयः इति रूपद्वयम् अस्माभिः साधितं। तदनन्तरं तत्र तवकममकावेकवचने नैव तस्मिन् नणि च युष्माकास्माकौ इति सूत्रम् अस्माभिः आदौ पठितं। तस्य च अर्थः दृष्टः यत् युष्मदस्मदोः एतौ अर्थात् युष्माक अस्माक इत्येतौ आदेशौ भवतः यदा परतः खञ् प्रत्ययः अण् प्रत्ययः च भवति। खञ्यणोः तत्र यथासङ्ख्यत्वं तु नास्ति। अतः एव खञः पक्षे यौष्माकास्माकादेशे च सति यौष्माकीनः इति रूपद्वयम्, अणः पक्षे यौष्माकः आस्माकः इति रूपद्वयम् अस्माभिः साधितं। ततः परं तवकममकावेकवचने इति सूत्रम् अस्माभिः पठितं। तत्र एकार्थवाचिनः युष्मदस्मदोः तवकममकौ स्तः खञ्यणी च इति तस्य अर्थः अस्माभिः दृष्टः। तावकीनः तावकः मामकीनः मामकः इत्यादीनि उदाहरणानि तत्र साधितानि। तत्र छ प्रत्ययपक्षे तु अस्माभिः विशिष्टा एव काचित् व्यवस्था तत्र दृष्टा। तदर्थं सूत्रम् आरब्धं प्रत्ययोत्तरपदयोश्च इति। तस्य अर्थः मपर्यन्तयोः एतयोः एकार्थयोः नाम कयोः युष्मदस्मदोः त्वमौ स्तः प्रत्यये उत्तरपदे च परतः। तर्हि तत्र प्रत्यये परतः अस्माभिः उदाहरणद्वयं दृष्टं, त्वदीयः मदीयः इति। उत्तरपदे परतः तु त्वत्पुत्रः मत्पुत्रः इति इदम् उदाहरणद्वयं तत्र साधितं। ततः एतावान् विषयः गतपाठे पठितः। गतपाठस्य अन्तिमा च पङ्क्तिः इत्थम् आसीत्, उत्तरपदे परतः क्षन्तव्यः उत्तरपदे तु परे त्वत्पुत्रो मत्पुत्र इत्युदाहरणम्। एतावद् अस्माभिः तत्र दृष्टम्। इदानीम् अस्य तत्र प्रकरणस्य अग्रिमं पाठं वयं स्वीकृत्य पठामः। अग्रिमः पाठः आरब्धः भवति। 13 पाठः अस्माकं क्रमे। सूत्रम् अग्रिमं पठनीयम् अस्ति। तच्च सूत्रं भवति एवम्, अर्धाद्यत् इति। सूत्रस्य पदच्छेदं वयं पश्यामश्चेत् सूत्रे द्वे पदे स्तः। अर्धात् इति एकं, यत् इति अपरं। तत्र
अर्धात् इति पञ्चम्यन्तं भवति, यत् इति प्रथमान्तं भवति। प्रकृतसूत्रं प्रति शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अनुवर्तते। सम्यक्। ततः सूत्रार्थ अर्ध इत्यस्मात् शब्दात् तत्र यत् इति प्रत्ययः शैषिकः भवति। एवं खलु। रूपं निर्मीयते अर्ध्यः इति। तत्र व्याख्याता कथयति अर्ध्य इति अर्धे जातादिः इत्यर्थः इति कथयति। नाम अर्धे यः जायते सः अर्ध्यः। ततश्च अग्रे कथयति सपूर्वपदाट्ठच् वाच्यः इति वार्तिकं भाष्ये स्थितम्। बालेयार्थिकः नाम भाष्ये विशिष्टम् एकं वार्तिकम् उक्तं वर्तते। तद् वार्तिकम् अत्र कौमुद्यां न पठितं। वस्तुतः अत्र अन्योपि कश्चन विशेषः वर्तते। किं वार्तिकं सपूर्वपदाट्ठच् नाम पूर्वपदसहितः यदि अर्धशब्दः तस्मात् शैषिकः अर्थः यदि विवक्षितः तर्हि ठच् प्रत्ययः वक्तव्यः। तत्र भाष्ये इदमपि उदाहृतं बालेयार्थिकः इति। एवं खलु। बालेयस्य अर्धं बालेयार्धम् अथवा प्रकारान्तरेणापि विग्रहः शक्यः। तत्र बालेयार्ध इति शब्दः भवति। तत्र पूर्वपदं बालेय, उत्तरपदम् अर्ध। एवं खलु। ततः तस्मात् तत्र बालेयस्य अर्धे अथवा बालेयार्धे भवः अथवा जातादिः इत्यादिषु शैषिकेषु अर्थेषु विवक्षितेषु तत्र यत् इति प्रत्ययः न भवति। केन अर्धाद्यत्, परन्तु तत्र ठच् इति प्रत्ययः भवति इति वार्तिकं तत्र वर्तते, तत्र उच्यते। अतः बालेयार्धिकः इति भवति तत्र रूपम्। सम्यक्। अयं विषयः कौमुदीकारेण अत्र नोक्तः, कदाचित् प्रौढमनोरमायाम् उक्तः वा न वा इति द्रष्टव्यम्। भवतु। ततः अग्रे अस्मिन् सूत्रे एतावानेव विशेषः। वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति एवं परावराधमोत्तमपूर्वाच्च इति। तस्य सूत्रस्य पदच्छेदं सर्वादौ पश्यामः। तत्र परावराधमोत्तमपूर्वात् इति पञ्चमी विभक्तेः एकवचनं भवति। च इति अव्ययपदं भवति। समीचीनम्। अर्धाद्यत् इत्यस्मात् सूत्रात् यत् इति अनुवर्तते। अस्तु, अनुवृत्तिं पश्चात् पश्यामः। आदौ तावत् विग्रहं कुर्मः। परावराधमोत्तमपूर्वात् इति अस्ति। परञ्च अपरञ्च अधमञ्च उत्तमञ्च परावराधमोत्तमपूर्वम् उत्तमञ्च पूर्वञ्च पूर्वमपि अस्ति खलु। तस्मात् परावराधमोत्तमपूर्वात् इति। एवं खलु। तत्र समाहारद्वन्द्वात् पञ्चमी विभक्तेः एकवचने परावराधमोत्तमपूर्वात् इति भवति। भवतु नाम शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतत् सर्वमपि प्रकृते अनुवर्तते। समीचीनम्। ततः सूत्रार्थः। व्याख्यात्र किमुच्यते तत् पश्यामः। परावर अर्धाद्यदिति शेषः अर्धाद्यत् इति नाम परा तत्र
सूत्रं पश्यन्तु। परावराधमोत्तमपूर्वः यदि अर्धशब्दः वर्तते तस्मात् अर्धशब्दात् यत् इति प्रत्ययः भवति इति। अर्धात् यत् इति अर्धात् इति इत्यपि अनुवर्तते, यत् इत्यपि अनुवर्तते। अर्धात् यत् इति समग्रम् अपि सूत्रं प्रकृते अनुवर्तते। समीचीनम्। तत्र सूत्रार्थं पश्यन्तु। व्याख्याता किमपि अन्यदपि कथयति। अवरशब्दः दन्तोष्ठ्यवकारमध्यः इति। वकारस्य दन्तोष्ठम् इति खलु उच्यते। अतः दन्तोष्ठ्यवकार नाम दन्तोष्ठ्यः वर्तते सः। कः? अवरशब्दः। कीदृशः? वकारमध्यः नाम यस्मिन् वकारः दन्तोष्ठ्यः मध्ये वर्तते तादृशः अवरशब्दः प्रकृतसूत्रे वर्तते अबर इति। तत्र पवर्गस्य बकारम् अत्र न कदाचित् भवन्तः चिन्तयेयुः। अवर इति स्पष्टतार्थं कथयन् अस्ति, यद्यपि तत्तु सूत्रं दृष्ट्वापि ज्ञायते। आम्, मूले सूत्रार्थः नोक्तः अविशेषात्। साक्षात् उदाहरणानि दत्तानि वर्तन्ते। सूत्रार्थश्च अस्माभिः अवगत एव इति अहं चिन्तयामि। नाम अर्धशब्दः यदा तत्र आमाम् अत्र किञ्चित् परिष्करणीयं। मया विग्रहः सम्यक् न कृतः। मया पूर्वशब्दः अपि समाहारे निवेशितः, नैव तथा न। पुनः विग्रहं वदामि। परावराधमोत्तमपूर्वं क्षन्तव्यः। परावराधमोत्तमं पूर्वं यस्य सः परावराधमोत्तमपूर्वः कः? अर्धशब्दः। तादृशात् तस्मात् परावराधमोत्तमपूर्वात् एवं विग्रहः कृतः। मया कश्चन कर्तव्यः, एवं विग्रहः कर्तव्यः। मया कश्चन दोषः पूर्वं पूर्वशब्दः अपि नाम समग्रेपि समग्रस्यापि पदस्य समाहारद्वन्द्वं विधाय पूर्वशब्दः तत्र कृतः। सः दोषः परिष्करणीयः भवतु नाम। तर्हि अस्तु, सूत्रार्थः कथं तर्हि सम्पन्नः भवति इति चेत् परपूर्वात् अर्धशब्दात् अर्थात् परार्ध इत्यस्मात् शब्दात्, अवरपूर्वात् अर्धशब्दात् अर्थात् अवरार्ध इति शब्दात्, ततः अधमपूर्वात् अर्धशब्दात् अर्थात् अधमार्ध इति शब्दात्, ततः उत्तमपूर्वात् अर्धशब्दात् अर्थात् उत्तमार्ध इति शब्दात् तत्र यत् इति प्रत्ययः भवति। समीचीनं। तर्हि कति सन्ति एते? पर, अवर, अधम, उत्तम, चत्वारः वर्तन्ते। तर्हि चत्वारि रूपाणि अत्र भविष्यन्ति। सर्वेषु अपि रूपेषु अन्तिमं पदं तु अर्ध इत्येव भविष्यति। सम्यक्। परार्धे भवः इति अर्थे परार्धशब्दात् यति सति परार्ध्यं। सम्यक्। परार्धय यस्येति चैतन्येन अकारलोपः परार्ध्य परार्थ्य सु अं पूर्वरूपादिकं विधाय परार्ध्यम् इति सिद्ध्यति। ततः अवरार्ध्यम्। अवरार्धे भवः भवम् अथवा जातादिकं किमपि अवरार्ध्यम्। एवमेव अधमार्धे भवम् अधमार्ध्यम्। उत्तमार्धे भवम् उत्तमार्थ्यम्। सर्वत्रापि तत्तच्छब्दात् यत् प्रत्ययः अकारस्य लोपे सति तत्र तदेव अवरार्ध्यम् अधमार्थ्यम् उत्तरार्ध्यम् इत्यादीनि उदाहरणानि सिद्धानि भवन्ति। सर्वत्रापि सुप्रत्ययः अन्ते आगच्छति, तस्य स्थाने अं पूर्वरूपं तत्र नपुंसकलिङ्गे रूपश्रवणं भवति। विशेष्यपदं यदि तत्र भिन्नलिङ्गे वर्तते तर्हि तु तत्र भिन्नलिङ्गमपि अस्य पदस्य भवितुम् अर्हति। कुतः? तद्धितप्रत्ययः खलु वर्तते अत्र। तद्धितान्ताः शब्दाः प्रायशः विशेषणभूताः भवन्ति इति तदा तदा अस्माभिः उच्यते। भवतु नाम। आम्, अस्मिन् सूत्रे तावत् एतावानेव विशेषः।
अग्रिमं सूत्रमिदानीम् उच्यते, तच्च एवं वर्तते। दिक्पूर्वपदाठिं च इति। दिक्पूर्वपदात् इति एकं पदं पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। ठञ् इति प्रथमाविभक्तेः एकवचनान्तं भवति। च इति तत्र अव्ययपदं भवति। समीचीनम्। ततः अत्र विग्रहो ज्ञेयः। दिक्पूर्वपदात् इति योऽयं विग्रहः कृतः अस्य, नाम इति यदिदं पदं वर्तते अस्य कथं विग्रहः इति चेत् तत्र दिक् पूर्वपदं यस्य तत् दिक्पूर्वपदं, नाम दिक्शब्देन अत्र दिग्वाचकः शब्दः ग्राह्यः। पूर्वोत्तरपश्चिम इत्यादयः, पूर्वोत्तरपश्चिमादयः अथवा पूर्वोत्तरदक्षिण पूर्वोत्तरपश्चिमदक्षिणादयः। समीचीनं। तर्हि एते प्रकृते शब्दाः, दिग्वाचकाः शब्दाः दिक्शब्देन अत्र स्वीकर्तव्याः। अतः तत्र दिक् पूर्वपदं यस्य कोऽर्थः ग्राह्यः, नाम दिग्वाचकः शब्दः पूर्वपदं यस्य तत् दिक्पूर्वपदं, तस्मात् दिक्पूर्वपदात् बहुव्रीहिः अत्र भवति। समीचीनं। ततः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतत् सर्वमपि अत्र लभ्यते। दिक्पूर्वपदात् ठञ् च, चकारः अपि सूत्रे वर्तते। द्वितीयं पदं तु ठञ्, तृतीयं पदं च इति भवति। समीचीनम्। अपि च मुख्यः यः अनुवर्तनीयः अत्र तद् अर्धात् इति, यत् इति च, अर्थात् अर्धाद्यत् इति सूत्रस्य अत्र अनुवृत्तिः भवति। व्याख्याता किं कथयति तत् पश्यामः। अर्धादित्येव परावरपूर्वार्धशब्दात् पूर्वसूत्रेण यदेव विशिष्य विहितत्वात् इति। अर्धादित्येव कथयति, परावरपूर्वार्धशब्दात् पूर्वसूत्रेण यदेव, एवं खलु। तत्र च इति उक्तं खलु। यत् प्रत्ययोऽपि भवति, यतः प्रकृते पश्यन्तु, एतेन सूत्रेण कः प्रत्ययः क्रियते, ठञ् इति प्रत्ययः क्रियते। चकारात् गतसूत्रात् यदपि अनुकृष्यते, नाम यत् प्रत्ययः अपि अत्र भवति, तदेव मूले उक्तं खलु, चाद्यत्। तद्विषये व्याख्याता कथयन्नस्ति किम्, अर्धात् इत्येव परावरपूर्वार्धशब्दात् पूर्वसूत्रेण यदेव, नाम पर अवर इति पूर्वं वर्तते यस्मात् अर्धशब्दात्, तादृशात् यत् प्रत्ययः तु प्राक्तनसूत्रेण एव सिद्धं भवति। कुतः? यतः तत्र परशब्दः अपि च अवरशब्दः इति गतसूत्रे एव खलु पठितं वर्तते। विशिष्य विहितत्वात्, नाम विशेषेण तेनैव सूत्रेण विधानं कृतं वर्तते। तर्हि अस्य सूत्रस्य किं प्रयोजनम्? अस्य सूत्रस्य नाम ठञ् अपि भवतु, तत्र चकारसामर्थ्यात् यदपि भवतु, केवलः ठञ् एव यदि आरब्धः स्यात् तर्हि तु कदाचित् अयं ठञ् तस्य यतः अपवादः स्यात्। अतः चग्रहणेन तत्र स्पष्टीकृतं। चग्रहणेन तत्र ज्ञापितं यत् नाम
यत् अपि भविष्यति ठञ् अपि भविष्यति तावदेव। तर्हि उदाहरणं दत्तं किं पौर्वार्धिकं पूर्वार्ध्यम् इति उदाहरणद्वयं। सम्यक् पूर्वार्धे भवम् अथवा पूर्वार्धे जातम् इत्यादि शैक्षिकार्थे पूर्वार्धे इति शब्दात् ठञ् प्रत्ययः आदिवृद्धिः। पौर्वार्ध ठ अर्थात् इकादेशः ठस्य एक इत्यनेन अलोपः पौर्वार्ध पौर्वार्धिक सु अं पूर्वरूपादिकं विधाय पौर्वार्धिकम् इति सिद्ध्यति। एवं खलु। ततः यतः पक्षे तु पूर्वार्ध्यम् इति समीचीनं। पूर्वार्ध्यम् इत्यत्र प्राक्तनसूत्रेण न सिद्ध्यति। एवं खलु। अतः एव परावरपूर्वार्थ अर्धशब्दात् तु पूर्वसूत्रेणैव सिद्ध्यति। कुतः प्राक्तनसूत्रे पूर्वपूर्ववत्वं न पठितं। पूर्वशब्दः अपि अर्धशब्दात् पूर्वं भवति इति न पठितं। कुतः पर अवर अधम उत्तम एते चत्वारः एव पूर्वं भवतु अर्धशब्दात् इत्येव तत्र उक्तं। पूर्व इति शब्दः न परिगणितः। अतः तत्र सर्वत्रापि अस्माभिः स्पष्टता कार्या। समीचीनम्। अस्तु, मन्ये अस्मिन् सूत्रे एतावानेव विशेषः। इदानीम् अग्रिमं सूत्रं तत्र पश्यामः। तच्च एवं ग्रामजनपदैकदेशादैण्ठञम् तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। ग्रामजनपदैकदेशात् पञ्चमी विभक्तेः एकवचनं भवति। ऐण्ठञम् इति प्रथमाविभक्तेः द्विवचनान्तं भवति। सम्यक्। कथं तत्र विग्रहः इति चेत् ग्रामश्च जनपदश्च ग्रामजनपदौ तयोः एकदेशः ग्रामजनपदैकदेशः। ग्रामस्य एकदेशः जनपदस्य च एकदेशः कश्चन अत्र विवक्षितः। तर्हि ग्रामश्च जनपदश्च ग्रामजनपदौ तयोः एकदेशः ग्रामजनपदैकदेशः तस्मात् ग्रामजनपदैकदेशात् इति। आदौ पश्यन्तु अत्र अस्माभिः द्वन्द्वसमासः कृतः। ततः षष्ठीतत्पुरुषः कृतः। नाम अन्ते तु अत्र षष्ठीतत्पुरुषः एव आश्रितः। अतः द्वन्द्वगर्भषष्ठीतत्पुरुषसमासः अत्र भवति। सम्यक् इति विग्रहे विशेषः भवतु। नाम ऐञ्च ठञ्च ऐण्ठञम् इतरेतर योगद्वन्द्वः भवति। सः तु विषयः स्पष्टः एव। अत्र किं कथयति व्याख्याता तत् पश्यामः। ग्रामजन अस्तु व्याख्यायां पश्चात् पश्यामः किं किम् अनुवर्तते तद् द्रक्ष्यामः। दिक्पूर्वपदाट्ठञ्च इत्यस्मात् सूत्रात् दिक्पूर्वपदात् इति अनुवर्तते। अर्धाद्यत् इत्यस्मात् अर्धात् इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वमपि प्रकृते लभ्यते। समीचीनम्। तर्हि सूत्रार्थः कथं? मूले पश्यन्तु। ग्रामैकदेशवाचिनः जनपदैकदेशवाचिनश्च। मम पुस्तके ज्ञानपदैकदेशवाचिनः इति जातमस्ति। तत्र ज्ञ इत्यस्य स्थाने ज इति कुर्मः। यदि भवतामपि पुस्तके सः लेखनदोषः वर्तते। यदि नास्ति तर्हि तु क्लेशो नास्ति। अस्तु, इदानीं परिष्कृत्य पठामः। ग्रामैकदेशवाचिनः जनपदैकदेशवाचिनश्च दिक्पूर्वपदात्। एवं किल। नाम
देशवाची यः वर्तते, अपि च जनपदैकदेशवाची यः शब्दः वर्तते सः कीदृशः? दिक्पूर्वपदः सः भवतु, अर्धान्तश्च सः भवतु, तदेव अग्रे कथयति। दिक्पूर्वपदात् अर्धान्तात् ऐण्ठयं स्तः, नाम कश्चन शब्दः यस्य पूर्वपदं दिग्वाचकं भवतु, उत्तरपदम् अर्धशब्दः भवतु, सम्यक्, परन्तु तयोः उभयोः पूर्वोत्तरयोः मेलनेन ग्रामैकदेशवाच्यत्वं गम्यमानं स्यात्। नाम ग्रामैकदेशवाचकं तच्छब्दस्वरूपं स्यात्, अथवा जनपदैकदेशवाचकं तच्छब्दस्वरूपं स्यात्। समीचीनम्। ततः उदाहरति, इमे अस्माकं ग्रामस्य जनपदस्य वा पौर्वार्धाः पौर्वार्धिकाः इति। इमे अस्माकं ग्रामस्य जनपदस्य वा, नाम उभयथापि विग्रहः क्रियमाणः वर्तते। ग्रामजनैक वाचित्वेनापि जनपदैकदेशवाचित्वेनापि विग्रहः प्रदर्श्यमानः वर्तते। तर्हि इमे अस्माकं जनपदस्य ग्रामस्य जनपदस्य वा पौर्वार्धाः पौर्वार्धिकाः इति। तर्हि तदेव पूर्वार्धे भवाः इत्येवं तत्र कर्तव्यः विग्रहः, अथवा प्रकृतिविग्रहः अयमेव विग्रहः प्रदर्शितः एव खलु। इमे अस्माकं ग्रामस्य जनपदस्य वा पौर्वार्धाः, तर्हि तत्र नाम पूर्वार्धे भवाः अथवा पूर्वार्धे जाताः इत्याद्यर्थेषु तत्र पूर्वार्ध इत्यस्मात् प्रत्ययः कर्तव्यः तत्र प्रकृतसूत्रेण ऐ अपि च ठञ् आदौ तत्र अयः पक्षे उदाह्रियमाणं वर्तते। अतः पूर्वार्ध ऐ तत्र आदिवृद्धिः पौर्वार्ध अलोपः पौर्वार्ध जसि प्रत्यये सति पौर्वार्धाः इति रूपं तत्र सिद्ध्यति। ठञ् एतेनैव खलु विधीयते, अतः पौर्वार्ध इत्यस्मात् शब्दात् तत्र ठञ् प्रत्यये सति पौर्वार्ध ठ इकादेशः, आदिवृद्धिः अलोपः पौर्वार्ध इका पौर्वार्धिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति पौर्वार्धिकः इति रूपं तत्र भवति सिद्धम्। समीचीनं। कथयति अग्रे, ग्रामस्य पूर्वस्मिन् अर्धे भवाः इति तद्धितार्थे समासः इति कथयति खलु। नाम केन? तद्धितार्थोत्तरपदसमाहारे च पूर्वस्मिन् अर्धे भवाः इत्यादि विग्रहे सति तेन प्रकृते समासः भवति। तद्धितार्थोत्तरपदसमाहारे च इति यदस्माभिः पूर्वं पठितं सूत्रं तत्पुरुषसमासप्रकरणे तेन, एवं खलु। अग्रे तत्र उच्यते ठञ्ग्रहणं स्पष्टतार्थं, तत्र व्याख्याता कथयति, ननु ऐ च इत्यतावदैव चकारात् ठञः अनुकर्षसिद्धेः, एवं खलु। गतसूत्रे ठञ् च इति पठितमेव खलु, तस्मादेव ठञ् एतत् सूत्रं प्रति अपि लब्धुं शक्यः खलु। अतः कथयति ननु ऐञ्च इति एतावतैव चकारात् ठञः अनुकर्षणसिद्धेः, ठञ्ग्रहणं व्यर्थम् इत्यतः। तर्हि तु ठञ्ग्रहणमिदं व्यर्थमेव स्यात्। अतः कथयति ठञ्ग्रहणमिति मूले पश्यन्तु, ठञ्ग्रहणं स्पष्टतार्थम् इति वा न वा? नाम स्पष्टतार्थम् इदम् उक्तम् अस्ति तावदेव, यद्यपि सत्यं गतसूत्रात् अनुवर्तनं शक्येत इति। अग्रे कथयति ननु ऐञ्च इत्युक्तेपि वा न वा?
ऐञ्च इति उक्ते सत्यपि सूत्रं यदि एतावदेव उच्येत कियत् ग्रामजनपदैकदेशादैञ इति कथयति। ऐञ्च इत्युक्तेपि चकारात् ठकः अनुकर्षः स्पष्टः इति। चकारात् ठञः अनुकर्षः स्पष्टः एव इत्यतः आह। ऐञ्च इत्युक्ते इत्युक्ते इत्यादि इति। नाम ऐञ्च इत्येतावदेव पठ्यते, ठञ्ग्रहणं न क्रियते यदि, तर्हि चकारात् ठञः ग्रहणं भविष्यत्येव खलु। अनुकर्ष तत् स्पष्टतया तत्र चकारबलात् ठञः अनुकर्षणं भविष्यत्येव। कुतः पुनः प्रकृते ठञ्ग्रहणं कर्तव्यम्? अतः कथयति चकारात् ठञः अनुकर्षः स्पष्टः एव इत्यतः आह। किमाह? ऐञ्च इत्युक्ते इत्यादि। मूले उक्तमेव खलु। ऐञ्च इत्युक्ते यतः अपि अनुकर्षः सम्भाव्येत इति। नाम ऐञ्च इत्येव यदि प्रकृतसूत्रे उच्येत तर्हि तत्र सूत्रे अर्धाद्यत् इत्यस्मात् सूत्रात् यतः अपि अनुकर्षणं स्यात्। यथा दिक्पूर्वपदात् ठञ्च इत्यनेन केवलः ठञ् एव विधीयते इति नास्ति, यदपि विधीयते। चाद्यत् तेन यत् प्रत्ययोपि विधीयते। एवं खलु। अतः तत्र यति सति अनिष्टं रूपं प्रकृते स्यात्। तद् नाम यति सति अत्र रूपं नापेक्षितं। प्रकृते तु ठञ् एव अपेक्षितः, अपि च अञ् एव अपेक्षितः। अतः स्पष्टतार्थम् एतामेव स्पष्टताम् अत्र कर्तुं नाम गतसूत्रात् नाम गतसूत्रं प्रति गतसूत्रे चग्रहणसामर्थ्यात् गतसूत्रे चग्रहणं कृतं खलु। गतसूत्रे चग्रहणसामर्थ्यात् यत् तत्र आयाति सः यत् पुनः परम्परया शृङ्खलया वा अग्रे न आगतः स्यात्, आगतः भवेत्। तदर्थं प्रकृते पूर्वस्मात् तत्र विशेषेण किमपि न स्वीकर्तव्यम्। अत्र वयम् अस्य पृथगेव विधानं कुर्मः इति कृत्वा ठञ् इति अत्र स्पष्टतार्थं पठितम्। अन्यथा यदपि अत्र स्यात् इति भ्रान्तिः कदाचित् स्यात्। कृते ठञ् ग्रहणे सूत्रेषु यदादयः ये पठिताः तेषाम् अवसरः अत्र न भवति। यदि ऐञ्च इति उच्येत प्रकृते तर्हि चकारग्रहणसामर्थ्यात् गतप्रपञ्चे अपि यद्यत् यः प्रत्ययः पठितः आसीत् तस्यापि प्राप्तेः प्रकृते तत्र सम्भ्रमः स्यात् इति एतदर्थं ठञ् ग्रहणम् अत्र पुनः कृतम् इति। सम्यक् इति एतावान् विशेषः ग्रामजनपदैकदेशादैण्ठञम् इति सूत्रगतः वर्तते। समीचीनं। ततः अत्र अस्माभिः अधुना अग्रिमं सूत्रं पठ्यते। तच्च अग्रिमं सूत्रं भवति एवं मध्याह्नः इति। तत्र मध्यात् इति पञ्चमी विभक्तेः एकवचनम् एकं पदं, मः इति प्रथमाविभक्तेः एकवचनान्तम् अपरं पदम्। व्याख्याता तत्र कथयति स्पष्टं तावदेव, नाम किमपि अत्र व्याख्येयम् इति नास्ति, परन्तु वयं तु व्याख्यास्यामः। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा शेषे इत्यादिकं सर्वमपि लभ्यते। मध्य इति शब्दात् शैशिके अर्थे म इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः। सम्यक्। मध्य म, ततः
तदेव मध्ये जातः मध्ये भवः इत्यादिषु अर्थेषु मध्यशब्दात् मप् प्रत्ययः मध्यम आदिवृद्धेः प्रसङ्गः नास्ति निमित्तं नास्ति अतः प्रवृत्तिरपि न भवति मध्यम सुप्रत्ययः सस्य ऋत्वे विसर्गे सति मध्यमः इति प्रयोगः भवति तत्र सिद्धः तावदेव समीचीनम् अग्रे अग्रिमं सूत्रं पश्यामः मध्यशब्दसम्बद्धम् एव अग्रिमम् अपि सूत्रं भवति सूत्रमेवम् असाम्प्रतिके इति व्याख्याता कथयति अ इति लुप्तप्रथमाकम् इति नाम तत् प्रथमाविभक्तेः एकवचनान्तमेव परन्तु तत्र प्रथमा नैव श्रूयते इति ततः साम्प्रतिके इति साम्प्रतिके इत्यत्र षष्ठीविभक्तिः वर्तते एकवचनं च वर्तते सम्यक् तत्र नाम प्रत्ययः समर्थानां प्रथमाद्वा प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः शेषे इत्यादिकम् अनुवर्तते कः अर्थः सूत्रस्य मध्यान्मः इत्यस्मात् सूत्रात् मध्यात् इत्यपि अनुवर्तते मः इति तु नानुवर्तते कुतः पृथक् प्रत्ययारम्भसामर्थ्यात् समीचीनं तर्हि तत्र उच्यते व्याख्यात्रा किमुच्यते तदपि पश्यामः मध्यादित्यनुवर्तते तदाह मध्यशब्दादिति भवतु मूले सूत्रार्थं पश्यन्तु मध्यशब्दात् अकारप्रत्ययः स्यात् साम्प्रतिके अर्थे इति साम्प्रतिके अर्थे गम्यमाने इदानीं साम्प्रतिकः अर्थः कः सा जिज्ञासा जायते साम्प्रतिकः अर्थः कः इति जिज्ञासोपशमनाय तु अस्माभिः तत्र अग्रिमं विवरणं द्रष्टव्यं किं कथयति व्याख्यातारं पश्यन्तु उदाहरणेनापि स्पष्टता भविष्यति परन्तु व्याख्यातारं पश्यन्तु सम्प्रतीत्यव्ययम् उत्कर्षापकर्षहीनत्वात्मक साम्ये वर्तते इति यद्यपि सम्प्रति इत्यस्य अन्येपि अर्थाः वर्तन्ते परन्तु सम्प्रति इति अव्ययम् एषु अर्थेषु अपि वर्तते नाम उत्कर्षापकर्षहीनत्वात्मकसाम्ये इति नाम यत्र उत्कर्षस्यापि हीनत्वं वर्तते अपकर्षस्यापि हीनत्वं वर्तते नाम न तु उत्कर्षः वर्तते न च तत्र कश्चन अपकर्षः वर्तते उत्कर्षः नाम तस्य अतीव उत्तमा स्थितिः अपकर्षः नाम अतीव तत्र शोचनीया स्थितिः अनुत्तमा स्थितिः अनुत्तमा नाम नया विग्रहे सति यः अर्थः लभ्यते न विद्यते उत्तमः अस्मात् तादृशः तु अर्थः अत्र न ग्राह्यः अस्तु तर्हि कथयति उत्कर्षापकर्षहीनत्वात्मकसाम्ये नाम यत्र साम्यं भवति नोत्कर्षः वर्तते न चापकर्षः वर्तते समीचीनं भवतु इतः अग्रिमं द्रक्ष्यामः आदौ उदाहरणं साधयित्वा आगच्छामः उदाहरणं दत्तं तत्र मूले पश्यन्तु उत्कर्षापकर्षहीनो मध्यो वैयाकरणः इति प्रकृते मध्यशब्दात् अ इति प्रत्ययः अत एव तत्र स्पष्टतार्थं किम् उक्तवान् अकारप्रत्ययः इति एवं खलु नाम अ इति रूपः प्रत्ययः अतः मध्य अ इत्यवस्थायाम् अस्य
मध्य इति शब्दस्य यकारोत्तरवर्तिनः अकारस्य लोपः। मध्य सुप्रत्ययः सस्य ऋत्वे विसर्गे सति मध्यः इति रूपं सिद्ध्यति। एवं खलु? तर्हि पश्यन्तु, अयमर्थः वर्तते। यस्य उत्कर्षो नास्ति, अपकर्षो नास्ति, तादृशः अयं वैयाकरणः मध्यः अस्ति। नाम जानाति, परन्तु अतीव उत्तमतया जानाति इत्यपि नास्ति, न चातीवाधमतया जानाति अथवा बहु न्यूनं। नाम अयं बहु उत्तमः, नाम अस्य अतीव उत्कर्षः अस्ति पाणिन्यादिवत् तदपि न। आं किमपि इको एणचि इत्यपि न जानाति। एवं खलु? तत्र वृद्धिरादैच् इति आ ऐ औ इत्येतेषाम् आ वृद्धिः इति संज्ञा भवति इत्यपि न जानाति। सः मध्यः नैव, सः तु अधमः, परन्तु किञ्चित् सम्यगेव जानाति, वक्तुं शक्नोति, सूत्रार्थं वा वक्तुं शक्नोति, उदाहरणसिद्धिं कर्तुं शक्नोति, अपेक्षिते काले तस्य उदाहरणस्य विनियोगमपि कर्तुं शक्नोति इति एतादृशः यदि कश्चन, तर्हि सः मध्यः इत्युच्यते। सः वैयाकरणः मध्यः वैयाकरणः भवति। एवमेव अन्येषु उदाहरणेषु अथवा अन्येषामपि तत्र उत्कर्षापकर्षत्वहीनत्वं, तत्र उत्कर्षापकर्षत्वहीनयुक्तं साम्यं यदि वक्तुम् इष्यते, तर्हि अस्य प्रयोगः भवितुमर्हति तत्तल्लिङ्गे। बहु नाम अत्र सम्प्रतिशब्दविषये व्याख्यात्रा किञ्चित् उच्यमानं वर्तते। अस्तु, अन्यदपि एकम् उदाहरणमस्ति, पश्यन्तु। मध्यन्दारु एवं खलु? दारु नाम काष्ठम्। आम्, अस्तु, बहु अस्य नाम उत्कृष्टमपि नास्ति, निकृष्टमपि नास्ति, अपकर्षयुक्तमपि न वर्तते। अतः अस्तु, सम्यगेव अस्ति, मध्यं वर्तते इदं दारु। दारुशब्दः नपुंसकलिङ्गे, एवं खलु? भाषान्तरे कदाचित् दारुशब्दस्य अन्यः अर्थः अपि भवति। संस्कृते तु दारु अर्थात् काष्ठं भवतु। ततः व्याख्याता कथयति, तैत्तिरीये अनाप्तश्चतुरात्रोऽतिरिक्तः षड्रात्रोऽथवा एष सम्प्रति यज्ञो यत्पञ्चरात्रः। गतपङ्क्त्या सम्बन्धः अस्ति। मया मध्ये अर्धविरामात् परम् एषा पङ्क्तिः पठिता, पुनः पठामि आरम्भात्। सम्प्रतीत्यव्ययम् उत्कर्षापकर्षहीनत्वात्मकसाम्ये वर्तते। नाम अस्मिन् अर्थे वर्तते, यश्च अर्थः उदाहरणपूर्वकम् अस्माभिः व्याख्यातः। अग्रे कथयति, तैत्तिरीये नाम तैत्तिरीये इत्थं तत्र अस्य उदाहरणमपि दृश्यते इति। अनाप्तश्चतुरात्रोऽतिरिक्तः षड्रात्रोऽथवा एष सम्प्रति यज्ञो यत्पञ्चरात्रः इति वा तथा दर्शनात् इति। नाम तथा तत्र तैत्तिरीये ग्रन्थे दृश्यते। यद्यपि या पङ्क्तिः प्रकृते प्रदत्ता, अनाप्तश्चतुरात्रोऽतिरिक्तः षड्रात्रोऽथवा एष सम्प्रति यज्ञो यत्पञ्चरात्रः इति। एवं खलु? तत्र तद् सम्प्रति इति शब्दस्य तादृशः अर्थः स्वीकृतः वर्तते। नाम उत्कर्षापकर्षहीनत्वात्मकसाम्यम्। अयं यज्ञः यदि क्रियते, अस्मिन् समये क्रियते, अनाप्तः चतुरात्रोऽतिरिक्तः, आप्तः नास्ति सः यज्ञः, षड्रात्रः अथवा एषः सम्प्रति यज्ञः यत्पञ्चरात्रः, पञ्चरात्रः यः यज्ञः सः सम्प्रति वर्तते, अव्ययं तद् सम्प्रति, नाम कीदृशः मध्यः वर्तते इति। उत्कर्षापकर्षहीनत्वं तत्र नास्ति, उत्कर्षापकर्षत्वहीनत्वं तत्र अस्ति इति। उभयोः साम्यम् अस्ति, नोत्कृष्टत्वं वर्तते, न च तस्य अतीव अपकर्षत्वं वर्तते इति। इत्यत्र तथा दर्शनात् इति।
अस्य अर्थमपि कथयति। पञ्चरात्रौ न न्यूनो नाप्यतिरिक्तः समः इत्यर्थः। नाप्यतिरिक्तः समः इत्यर्थः। तत्र तैत्तिरीये या पङ्क्तिः प्रदत्ता वर्तते तस्याः पङ्क्तेः अत्र अर्थविवरणं विवरणनं कुर्वन् कथयति। किं पञ्चरात्रः यः वर्तते, यज्ञः, सः न न्यूनः, तथा तस्य अवरत्वमपि न वर्तते, नातिरिक्तः, अपि च न च तस्य किमपि औत्कृष्टत्वं तत्र वर्तते। समः नाम समत्वं वर्तते, तावदेव। एवं खलु। ततः कथयति प्रज्ञादित्वात् स्वार्थे अणितु साम्प्रतमित्यपि भवति। नाम प्रज्ञादिगणे अस्य तत्र सम्प्रतिशब्दस्य अन्तर्भावं यदि कुर्मः तर्हि अणि सति साम्प्रतं सम्प्रति अण् आदिवृत्ति साम्प्रति अ इकारस्य लोपः साम्प्रत् असाम्प्रत सु अं पूर्वरूपादिकं विधाय साम्प्रतम् इति भवति तत्र रूपं सिद्धं। सम्यक्। अग्रे उच्यते एतर्हि सम्प्रति इति कोशादि इदानीम् इत्यर्थे अपि। एवं खलु। सम्प्रति इत्यस्य यः अर्थः सः एव अर्थः साम्प्रतम् इत्यस्यापि भवति इति। परन्तु एतर्हि सम्प्रति कोशे इदानीम्, एतर्हि अर्थात् इदानीम् अथवा सम्प्रति इति कोशे यदा अयमपि कश्चन अर्थः विशिष्टः दृश्यते इति कथयति वा न वा। तर्हि प्रकृते तु तदेव अग्रे कथयन् प्रकृते तु साम्यं विवक्षितम्। अस्मिन् सूत्रे तु साम्यमेव विवक्षितं। सम्यक् पश्यन्तु, इदानीम् अधुना एतत् वक्तुम् एतर्हि इत्यपि अस्माभिः अव्ययं प्रयोक्तुं शक्यते। अस्तु। ततः अग्रे अग्रिमं सूत्रम् अधुना पठ्यते। अस्मिन् सूत्रे तु तावान् अयमेव विशेषः। अग्रिमं सूत्रं वर्तते द्वीपादनुसमुद्रं यञ् इति। तत्र द्वीपात् इति पञ्चम्यन्तं पदं पञ्चमी विभक्तेः एकवचनान्तम् अनुसमुद्रम् इति अव्ययं भवति। अव्ययीभावसमासः अत्र भवति। यञ् यञ् इत्यत्र प्रथमा विभक्तिः भवति। किं कथयति व्याख्याता? अनुसमुद्रमिति सामीप्ये अव्ययीभावः। सामीप्ये अव्ययीभावः पठितः खलु। अव्ययं समीपसमृद्धिः इत्यादिना तदेव अत्र वर्तते। समुद्रस्य समीपम् इत्यर्थः। नैव कथयति अनुसमुद्रमिति सप्तम्यन्तम्। नाम तत्र सप्तम्यामपि अनुसमुद्रमिति रूपं भवति खलु। अव्ययीभावे अस्माभिः विशिष्टा व्यवस्था दृष्टा। विद्यमानात् इत्यध्याहार्यं नाम विद्यमानात् इत्यस्य अध्याहारः कर्तव्यः इति। अनुसमुद्रं विद्यमानात् नाम अनुसमुद्रम् इत्यस्मिन् विद्यमानात् इति अध्याहृत्य तत्र सूत्रार्थः वक्तव्यः। तदाह समुद्रस्य समीपम् इति। मूले पश्यन्तु, समुद्रस्य समीपे यो द्वीपः तद्विषयात् द्वीपशब्दात् ञञ् स्यात् इति। एवं खलु। समुद्रस्य समीपे यः द्वीपः, द्वीपः नाम भूभागविशेषः, परितः जलं भवति, मध्ये कश्चन भूभागविशेषः दृश्यते अथवा भवति, द्वीपशब्दवाच्यः। अतः तत्र उच्यते समुद्रस्य समीपे यः द्वीपः तद्विषयात्, द्वीपशब्दात्, तद्विषयः नाम तादृशात् अर्थात्।
एवं खलु तद्विषयकद्वीपशब्दात् शैषिके अर्थे ञञ् इति प्रत्ययः भवति। द्वीपशब्दात् ञञ् स्यात् इति। सम्यक्। तत्र उदाह्रियते द्वैप्येति, अपि च द्वैप्या इति उदाहरणद्वयं खलु प्रतिपाद्यते। एवं खलु। तर्हि तत्र आदौ मूले किम् उदाहरणं दत्तं? द्वैप्यं। तर्हि कथं विग्रहः? द्वीपे भवम्। द्वीपादनुसमुद्रं ञञ् इत्यनेन ञञ् इति प्रत्ययः सप्तम्यन्तात् सुब्लुकि सति द्वीप ञञ् आदिवृद्धिः द्वैप या पकारोत्तरवर्तिनः अकारस्य लोपः द्वैपु या द्वैप्या सु अं पूर्वरूपं द्वैप्यम् इति भवति रूपं सिद्धं। सम्यक्। तत्र अग्रे कथयति। द्वैप्यम् इति रूपं कस्मिन् प्रत्ययपक्षे साधितम् अस्माभिः? ञञ् द्वीपादनुसमुद्रं ञञ् इति इत्यस्मिन् पक्षे। तत्र अग्रे विशेषः कश्चन उच्यमानः अस्ति। सः विशेषः अस्माभिः पूर्वं पठितः अस्ति, भवन्तः स्मरेयुः। किं कथयति व्याख्याता पश्यन्तु। ञञश्च इति ङीप्तुन कुतः अनपत्याधिकारस्थान्नेति तन्निषेधात् इति। भवन्तः तत्र स्त्रीप्रत्ययप्रकरणं पठितं किल अस्माभिः? एवं किल। तत्र ञञश्च इत्यनेन सूत्रेण किमुक्तं? हलः परस्य तद्धित यकारस्योवधः भूतस्य लोपः। नैव ञञश्च एवं खलु। ञञन्तात् ङीप् स्यात् इति तस्य अर्थः सरलः। तावत् ञञन्तात् स्त्रियां ङीप् स्यात्। तत्रैव वार्तिकम् अस्ति। ततः अग्रे एकं सूत्रं पठितं किं? हलस्तद्धितस्य। ततः परं वार्तिकं किम्? अनपत्याधिकारस्थान् न ङीप्। एवं खलु। तत्र अनपत्याधिकारस्थः यः यञ् तदन्तात् ङीप् प्रत्ययो न भवति, अपि तु अन्यविधप्रत्ययः भवितुम् अर्हति। सु अम् इति नपुंसकलिङ्गे वा अथवा पुल्लिङ्गे वा तत्र व्यवस्था भवितुम् अर्हति। ङीप् तु न भवति इति तत्र उक्तम्। अपत्याधिकारे तु ङीप् भवितुम् अर्हति स्त्रीत्वविवक्षायां। प्रकृते स्त्रीत्वविवक्षायां ङीप् न, परन्तु टावेव। नपुंसकलिङ्गे तु तदेव सु अं पूर्वरूपादिकं भविष्यति, परन्तु स्त्रीत्वविवक्षायां ङीप् न भवति। प्रकृते स्त्रीत्वविवक्षायां टावेव भवति। अतः अन्यद् उदाहरणं तत्र उक्तं खलु मूले किं? द्वैप्या वा न वा? द्वैप्या एतावत्पर्यन्तं सर्वमपि सर्वापि सिद्धिः पूर्वदेव विग्रहः, पूर्वदेव तत्र प्रत्ययः। विग्रहे किञ्चित् द्वीपे भवा इति तत्र किञ्चित् व्यत्यासः तत्र दृश्यते। सम्यक्। परन्तु ङीप् तु अत्र न, अत्र टावेव अनपत्याधिकारस्थात् इति वक्तव्यम्। अयं ञञ् अपत्याधिकारस्थः न, अयं तु ञञ् शैषिकः ञञ् वा न वा? शैषिकः ञञ् चेत् तत्र ङयन्तात् ङीप् न टावेव। अतः द्वैप्या यकारोत्तरवर्तिनः अकारस्य लोपः द्वैप्य द्वैप्या इति रूपं तत्र भवति सिद्धम्। सम्यक्। तदेव एतं विषयं पुनः स्मारयितुमेव वस्तुतः ग्रन्थकारः तत्र मूले द्वैप्या इति उक्तवान्। यद्यपि द्वैप्यम् इत्यनेनापि सर्वं सिद्ध्यति स्म खलु, तथापि पठितां व्यवस्थां जानीयुः। यस्याः व्यवस्थायाः अत्र प्रयोजनस्य वास्तविकं स्थलम् आपन्नं वर्तते। अतः
स्मारितवान्, उदाहरणेन स्मारितवान्, तावदेव। समीचीनम्। अयं विशेषः अस्मिन् सूत्रे। इदानीम् अग्रिमं सूत्रं प्रविशामः। तत्र शैशिके एव विशिष्टः अवान्तराधिकारः अपि कालाधिकारः अपि आरब्धः भवति। शैशिकार्थोऽपि भविष्यति, परन्तु शब्दः कालवाचकः गृहीष्यते। इतः आरभ्य क्व यावत् कालाधिकारः भवति इत्यादिकमपि सर्वं वक्ष्यते। समीचीनम्। सूत्रं कालाठ्ठञ् इति। समीचीनं। तत्र कथयति कालवाचिभ्यष्ठञ् स्यात् इति मूले कथयति। आदौ तथापि प्रकृते विग्रहादिकं सर्वं पदपरिचयादिकं सर्वं द्रष्टव्यं। यद्यपि सामान्यमेव कालात् पञ्चम्यन्तं ठञ् इति प्रथमान्तं। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद् वा शेषे इत्यादिकं सर्वं लभ्यते। तर्हि कोऽर्थः? तदेव मूले कः अर्थः कृतः? कालवाचिभ्यः ठञ् स्यात् इति खलु। नाम कालवाचकाः ये शब्दाः तेभ्यः ठञ् इति प्रत्ययो भवति इति। शैशिकः सः ठञ्। शेषश्च कः इति वयं जानीमः। सम्यक्। व्याख्याता कथयति कालशब्दस्य एव न ग्रहणं, कालशब्दस्यैव न ग्रहणम्, अर्थात् कालशब्दस्य एव न ग्रहणं, किन्तु कालशब्दस्य कालविशेषवाचकानां च ग्रहणम् इति। इति तदस्य परिमाणं संख्यायाः इति सूत्रभाष्ये स्पष्टम्। एवं खलु। संख्यायाः अतिशदन्तायाः कन् इति विवक्षितं स्यात् वा द्वितीयं सूत्रं। विशेषाय तु भाष्यं द्रष्टव्यं। नाम तदस्य परिमाणं संख्यायाः अतिशदन्तायाः कन् इति सूत्रभाष्ये स्पष्टं। किं स्पष्टं? कालशब्दस्यैव न ग्रहणं। क्व? कालाठ्ठञ् इत्यत्र। किन्तु कालशब्दस्य कालविशेषवाचकानां च ग्रहणं, नाम कालशब्दस्यापि भवति, कालविशेषवाचकाः सन्ति ये शब्दाः तेषामपि भवति इति अवधानं कर्तव्यम्। काल, क, आल, अ इति आनुपूर्वी युक्तस्य शब्दस्यापि ग्रहणं वर्तते, तद्वाचकानामपि वर्तते इति भाष्यात् ज्ञायते इत्यर्थः। समीचीनं। तदाह नाम सूत्रार्थमेव तत्र कालवाचिभ्य इति। आमां तदाह कालवाचिभ्य इति सः तु दृष्टः अस्माभिः, सूत्रार्थस्तु दृष्टः। व्याख्यायाम् इति एतदनन्तरं पूर्णविरामं स्थापयन्तु यदि भवतां तत्र पुस्तके नास्ति। यदि अस्ति तर्हि तु वरं, नास्ति चिन्ता। अग्रे कथयति, उदाहरति किम्? सायं प्रातिकः, ततः अपि पूर्वं मासिकम् इति खलु उदाहृतं। तद् आदौ द्रष्टव्यं। कथं तर्हि तस्य विग्रहः कर्तव्यः? मासे जातं, मासे भवं, मासिकम् इति खलु। मासशब्दात् ठञ् प्रत्ययः, कालाठ्ठञ् इत्यनेन ज्ञत्वात् पर्जन्यवल्लक्षणप्रवृत्त्या मास इति शब्दे मास तत्र वृद्धिः, मकारोत्तरवर्तिनः आकारस्य। मास ठ इकादेशः अलोपः, मास् इक, मासिक, सु सस्यरूपविसर्गे सति मासिकः, अथवा नपुंसकलिङ्गं चेत् सु इत्यस्य स्थाने अमादेशः पूर्वरूपादिकं विधाय मासिकम् इति सिद्ध्यति। एवं खलु। ततः सांवत्सरिकं, संवत्सरे जातं भवं वा इति विग्रहे सति संवत्सर ङि इति सप्तम्यन्तात् ठञ्, संवत्सर ठञ्, इकादेशः संवत्सर इक। समीचीनम्। आदिवृद्धिः, अलोपः, सांवत्सर इक, सांवत्सरिक, सुप्रत्ययः सस्यरूपविसर्गे सति सांवत्सरिकः अथवा सांवत्सरिकम् इति तत्र भवति रूपं सिद्धं। समीचीनं भवतु। अत्र सन्ति अन्यानि अपि उदाहरणानि, किञ्च विशिष्टाः
काव्यप्रयोगगताः विचाराः अत्र कृताः वर्तन्ते। तांश्च विचारान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। भवतु मङ्गलं। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अयं तद्धितेषु शैशिकप्रकरणस्यास्य 13 पाठः सम्पन्नतां गतः।